शिवाय वंदे वंदारु मंदार मिंदिरानंद कंदलम अमंदानंद संदोह बंधुरम सिंधुराननम अंगं हरेः पुलक भूषणमाश्रयन्ति मृंगांगनेव मुकुलाभरणं तमालम् अंगीकृताखिल विभूतिरपांगलीला मांगल्यदास्तु मम मंगलदेवतायाः मुग्धा मुहिर्विदधति वदने मुरारे प्रेमत्र पाप्रणहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसन्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षा मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमेक्षणार्धम् इन्दीवरोदर सहोदर मिन्दिरायाः अमीलिताक्षमधिगम्य मुदा मुकुन्दा मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनीकपद्मनेत्रम् भूत्यै भवेन्मम भुजङ्गसेयाङ्गनायाः कालान्भुताळि ललितोरसि कैटभारे धाराधरे स्फुरतिया तटिदङ्गनेवा मातः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायाः बाह्वन्तरे मुरजितः श्रितकौस्तुभेया हारावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजिमधुमाधिनि मन्मथेना मय्यापते तदिह मन्धरमीक्षणार्थं मन्दालसञ्च मकरालयकन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्ग शिशौ विषण्णे दुष्कर्म धर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनान्भुवाः इष्टाविशिष्टमतयोऽपि नरा यया दयार्धा दृष्टास्तिविष्टपपदं सुलभं भजन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषीष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शेकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैक गुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाळीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूमि नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु सेङ्गायुध वल्लभायै
नमोस्तु देव्यै भृगुनन्दनायै नमोस्तु विष्णोरुरसिस्थितायै नमोस्तु लक्ष्मी कमलालयायै नमोस्तु दामोदर वल्लभायै नमोस्तु कांति कमलेक्षणायै नमोस्तु भूत्यै भुवन प्रसूत्यै नमोस्तु देवाधिभिरर्चितायै नमोस्तु नन्दात्मजवल्लभायै संपत्करानि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षी त्वद्वन्दनानि दुरिता हरणोद्यतानि मामेव मातरनिसं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारी हृदयेश्वरीं भजे सरसि जनयने सरोजहस्ते धवलतरासुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् दिग्धस्थितिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथ गृहिणी ममृताब्धिपुत्री कमले कमलाक्ष वल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः बिल्वाटवीमध्यलसरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टां पदान् भोरुह पाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मी कमलासनपाणिना ललाटे लिखिता मक्षरपङ्क्तिमस्य जन्तोः परिमार्जय मातरङ्घ्रिणा ते धनिकद्वारनिवास दुःखदोग्रीम् अम्भोरुहं जन्मगृहं भवत्याः वक्षस्थलं भद्रगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम् स्तुवन्ति ये स्तुतिभिः रमाभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमा गुणाधिका गुरुतरभाग्यभाजिनो भवन्ति ते भुवि बुधभावितासयाः कनकधारास्तवं यश्चङ्कराचार्यनिर्मितं त्रिसञ्चम्य पठे नित्यं स कुबेर समो भवेत् वन्दे वन्दारु मन्दारमिन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति मृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया
हिर्विदधति वदने मुरारे प्रेमत्र पाप्रणहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसन्भवायाः विश्वामरेन्द्रपद विभ्रमदानदक्षा मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमेक्षणार्धम् इन्दीवरोदर सहोदर मिन्दिरायाः अमीलिताक्षमधिगम्य मुदा मुकुन्दा मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनीकपद्मनेत्रम् भूत्यै भवेन्मम भुजङ्गसेयाङ्गनायाः कालान्भुताळि ललितोरसि कैटभारे धाराधरे स्फुरतिया तटिदङ्गने वा मातः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायाः बाह्वन्तरे मुरजितः श्रितकौस्तुभेया हारावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाधिनि मन्मथेना मय्यापते तदिह मन्धरमीक्षणार्थं मन्दालसञ्च मकरालयकन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्ग शिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनान्भुवाः इष्टाविशिष्टमतयोऽपि नरा यया दयार्धा दृष्टास्तिविष्टपपदं सुलभं भजन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषीष्टमम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वज सुन्दरीति शेकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैक गुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोस्तु नाळीकनिभाननायै नमोस्तु दुग्धोदधिजन्मभूमि नमोस्तु सोमामृतसोदरायै नमोस्तु नारायणवल्लभायै नमोस्तु हेमाम्बुजपीठिकायै नमोस्तु भूमण्डलनायिकायै नमोस्तु देवादिदयापरायै नमोस्तु सेङ्गायुध वल्लभायै नमोस्तु देव्यै भृगुनन्दनायै नमोस्तु विष्णोरुरसिस्थितायै नमोस्तु लक्ष्मी कमलालयायै नमोस्तु दामोदरवल्लभायै नमोस्तु कान्ति कमलेक्षणायै नमोस्तु भूत्यै भुवनप्रसूत्यै नमोस्तु देवाधिभिरर्चितायै नमोस्तु नन्दात्मजवल्लभायै
संपत्करानि सकलेन्द्रिय नंदनानि साम्राज्य दान निरतानि सरोरुहाक्षी त्वद्वंदनानि दुरिता हरणोद्यतानि मामेव मातरनिसं कलयन्तु मान्ये यत्कटाक्ष समुपासना विधिः सेवकस्य सकलार्थ संपदः संतनोति वचनांगमानसेस्त्वां मुरारी हृदयेश्वरीं भजे सरसि जनयने सरोजहस्ते धवलतरासुक गंधमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवन भूतिकरी प्रसीद मह्यम् दिग्धस्थितिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारु जलप्लुतांगी प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथ गृहिणी ममृताब्धिपुत्री कमले कमलाक्ष वल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः बिल्वाटवी मध्यलसः सरोजे सहस्रपत्रे सुखसन्निविष्टां अष्टां पदान् भोरुह पाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मी कमलासन पाणिना ललाटे लिखिता मक्षर पंक्तिमस्य जन्तोः परिमार्जय मातरंघ्रिणा ते धनिकद्वार निवास दुःखदोग्रीं अम्भोरुहं जन्मगृहं भवत्याः वक्षस्थलं भद्रगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम् स्तुवन्ति ये स्तुतिभिः रमाभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमा गुणाधिका गुरुतर भाग्यभाजिनो भवन्ति ते भुवि बुधभावितासयाः कनकधारास्तवं यश्चंकराचार्य निर्मितं त्रिसंजम्य पठे नित्यं सकुबेर समो भवेत् वंदे वंदारु मंदार मिंदिरानंद कंदलम अमंदानंद संदोह बंधुरम सिंधुराननम अंगम हरेह पुलक भूषणम आश्रयन्ति मृंगांगनेव मुकुलाभरणम तमालम अंगीकृताखिल विभूतिरपांगलीला मांगल स्तु मम मंगल देवतायाः मुग्धा मुहिर्विदधति वदने मुरारे प्रेमत्रपा प्रणहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागर सन्भवायाः विश्वामरेन्द्र पद विभ्रम दान दक्षा मानंद हेतुरधिकं मुरविद्विषोपी ईशन्निषीदतु मयि क्षणमे क्षणार्धं इन्दीवरोदर
సహోదర మిందిరాయాః అమీలితాక్షమధిగమ్య ముదా ముకుందా మానందకందమనిమేషమనంగతంత్రం ఆకేకరస్థితకనీనీక పద్మనేత్రం భూత్యై భవేన్మమ భుజంగసేయాంగనాయాః కాలాన్భుతాళి లలితోరసి కైటభారీ ధారాధరే స్ఫురతియా తటిదంగనేవా మాతః సమస్త జగతాం మహనీయమూర్తిర్ భద్రాణి మే దిశతు భార్గవ నందనాయాః బాహ్వంతరే మురజితః శ్రుతకౌస్తుభేయా హారావళీవ హరినీలమయీ విభాతి కామప్రదా భగవతోపి కటాక్షమాలా కళ్యాణమావహతు మే కమలాలయాయాః ప్రాప్తం పదం ప్రథమతః ఖలు యత్ ప్రభావాత్ మాంగళ్యభాజి మధుమాధిని మన్మధేనా మయ్యాపతే తదిహ మందరమీక్షణార్థం మందాలసంచ మకరాలయ కన్యకాయాః దద్యాదయానుపవనో ద్రవిణాంబుధారా మస్మిన్న కించన విహంగ శిశౌ విషణ్ణే దుష్కర్మ ఘర్మమపనీయ చిరాయ దూరం నారాయణ ప్రణయినీ నయనాన్భువాః ఇష్టా విశిష్టమతయోపి నరా యయా దయార్ధా దృష్టాస్తివిష్టపపదం సులభం భజంతే దృష్టిః ప్రహృష్టకమలోదరదీప్తిరిష్టాం పుష్టిం కృషీష్ట మమ పుష్కరవిష్టరాయాః గీర్దేవతేతి గరుడధ్వజ సుందరీతి శేకంభరీతి శశిశేఖర వల్లభేతి సృష్టిస్థితి ప్రళయ కేళిషు సంస్థితాయ తస్తే నమస్త్రిభువనైక గురోస్తరుణ్యే శ్రుత్యై నమోస్తు శుభకర్మ ఫల ప్రసూత్యై రత్యై నమోస్తు రమణీయ గుణార్ణవాయై శక్తై నమోస్తు శతపత్ర నికేతనాయై పుష్టై నమోస్తు పురుషోత్తమ వల్లభాయై నమోస్తు నాళీక నిభాననాయై నమోస్తు దుగ్ధోదధి జన్మభూమి నమోస్తు సోమామృత సోదరాయై నమోస్తు నారాయణ వల్లభాయై నమోస్తు హేమాంబుజ పీఠికాయై నమోస్తు భూమండల నాయికాయై నమోస్తు దేవాది దయాపరాయై నమోస్తు సేంగాయుధ వల్లభాయై నమోస్తు దేవ్యై భృగునందనాయై నమోస్తు విష్ణోరురసిస్థితాయై నమోస్తు లక్ష్మీ కమలాలయాయై నమోస్తు దామోదర వల్లభాయై నమోస్తు కాంతి కమలేక్షణాయై నమోస్తు భూత్యై భువన ప్రసూత్యై నమోస్తు దేవాధిభిరర్చితాయై నమోస్తు నందాత్మజ వల్లభాయై సంపత్కరాణి సకలేంద్రియ నందనాని సామ్రాజ్య దాన నిరతాని సరోరుహాక్షి త్వద్వందనాని దురితా హరణోద్యతాని మామేవ మాతరనిసం కలయంతు మాన్యే యత్కటాక్ష సముపాసనా విధిః సేవకస్య సకలార్థ సంపదః సంతనోతి వచనాంగమానసే స్వాం
मुरारी हृदयेश्वरी भजे। सरसी जनयने सरोज हस्ते धवल तरासुक गंधमाल्य शोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवन भूति करी प्रसीद मह्यम। दिग्धस्थितिभिः कनक कुंभ मुखावसृष्टा स्वर्वाहिनी विमलचारु जलप्लुतांगी प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथ गृहिणी ममृताब्धिपुत्री। कमले कमलाक्ष वल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः। बिल्वाटवी मध्यलसरोजे सहस्रपत्रे सुखसन्निविष्टां अष्टां पदान् भोरुह पाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मी। कमलासन पाणिना ललाटे लिखिता मक्षर पंक्तिमस्य जन्तोः परिमार्जय मातरंघ्रिणा ते धनिकद्वार निवास दुःखदोग्रीम्। अम्भोरुहं जन्मगृहं भवत्याः वक्षस्थलं भद्रगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम्। स्तुवन्ति ये स्तुतिभिः रमाभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमा। गुणाधिका गुरुतर भाग्यभाजिनो भवन्ति ते भुवि बुधभावितासयाः। कनकधारास्तवं यश्चंकराचार्य निर्मितं त्रिसंध्यम्य पठे नित्यं सकुबेर समो भवेत्। वंदे वंदारु मंदारमिंदिरानंद कंदनम अमंदानंद संदोह बंधुरम सिंधुराननम। अंगं हरेः पुलकभूषणमाश्रयन्ति मृंगांगनेव मुकुलाभरणं तमालम्। अंगीकृताखिल विभूतिरपांगलीला मांगल्यदास्तु मम मंगलदेवतायाः। मुग्धा मुहिर्विदधति वदने मुरारे प्रेमत्रपा प्रणहितानि गतागतानि। मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागर सन्भवायाः। विश्वामरेन्द्रपद विभ्रमदान दक्षा मानन्द हेतुरधिकं मुरविद्विषोऽपि ईर्षन्निषीदतु मयि क्षणमेक्षणार्धम्। इन्दीवरोदर सहोदर मिन्दिरायाः अमीलिताक्षमधिगम्य मुदा मुकुन्दा मानन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थितकनीनीकपद्मनेत्रम् भूत्यै भवेन्मम भुजङ्गसेयाङ्गनायाः। कालान्भुताळि ललितोरसि कैटभारे धाराधरे स्फुरति या तटिदङ्गने वा
तातः समस्त जगतां महनीयमूर्तिर् भद्राणि मे दिशतु भार्गवनन्दनायाः बाह्वन्तरे मुरजितः श्रुतकौस्तुभेया हारावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजिमधुमाधिनि मन्मथेना मय्यापते तदिह मन्धरमीक्षणार्थं मन्दालसं च मकरालयकन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्ग शिशौ विषण्णे दुष्कर्म धर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनान्भुवाः इष्टाविशिष्टमतयोऽपि नरा यया दयार्धा दृष्टास्तिविष्टपपदं सुलभं भजन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषीष्टमम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शेकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्ये श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाळीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु सेङ्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मी कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्ति कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवाधिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्करानि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरिता हरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसे स्वां मुरारी हृदयेश्वरीं भजे सरसि जनयने सरोजहस्ते धवलतरासुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् दिग्धस्थितिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलप्लुताङ्गी
प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथ गृहिणी ममृताब्धिपुत्री कमले कमलाक्ष वल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः बिल्वाटवी मध्य लससरोजे सहस्रपत्रे सुखसन्निविष्टां अष्टां पदान् भोरुह पाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मी कमलासन पाणिना ललाटे लिखिता मक्षर पंक्तिमस्य जन्तोः परिमार्जय मातरंघ्रिणा ते धनिकद्वार निवास दुःखदोग्रीं अम्भोरुहं जन्मगृहं भवत्याः वक्षस्थलं भद्रगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम् स्तुवन्ति ये स्तुतिभिः रमाभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमा गुणाधिका गुरुतर भाग्यभाजिनो भवन्ति ते भुवि बुधभावितासयाः कनकधारास्तवं यश्चङ्कराचार्यनिर्मितं त्रिसञ्चम्य पठे नित्यं सकुबेर समो भवेत् वन्दे वन्दारु मन्दारमिन्दिरानन्दकन्दनम् अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति मृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहिर्विदधति वदने मुरारे प्रेमत्रपा प्रणहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसन्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षा मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदर सहोदर मिन्दिरायाः अमीलिताक्षमधिगम्य मुदा मुकुन्दा मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनीकपद्मनेत्रम् भूत्यै भवेन्मम भुजङ्गसेयाङ्गनायाः कालान्भुताळि ललितोरसि कैटभारे धाराधरे स्फुरतिया तटिदङ्गने वा मातः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायाः बाह्वन्तरे मुरजितः श्रितकौस्तुभेया हारावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात्
मांगल्य भाजी मधुमाधिनी मन्मथेना मय्यापते तदिह मन्धरमेक्षणार्थं मन्दालसञ्च मकरालय कन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्ग सिसौ विषण्णे दुष्कर्म धर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनान् भुवाः इष्टा विशिष्ट मतयोपि नरा यया दयार्धा दृष्टास्ति विष्टपपदं सुलभं भजन्ते दृष्टिः प्रहृष्ट कमलोदर दीप्तिरिष्टां पुष्टिं कृषीष्ट मम पुष्कर विष्टरायाः गीर्देवतेति गरुडध्वज सुन्दरीति शेकम्भरीति शशिशेखर वल्लभेति सृष्टिस्थिति प्रलय केलिषु संस्थिताय तस्यै नमस्त्रिभुवनैक गुरोस्तरुण्यै श्रुत्यै नमोस्तु शुभकर्म फलप्रसूत्यै रत्यै नमोस्तु रमणीय गुणार्णवायै शक्त्यै नमोस्तु शतपत्र निकेतनायै पुष्टै नमोस्तु पुरुषोत्तम वल्लभायै नमोस्तु नाळीक निभाननायै नमोस्तु दुग्धोदधि जन्मभूमि नमोस्तु सोमामृत सोदरायै नमोस्तु नारायण वल्लभायै नमोस्तु हेमाम्बुज पीठिकायै नमोस्तु भूमण्डल नायिकायै नमोस्तु देवादि दयापरायै नमोस्तु सेंगायुध वल्लभायै नमोस्तु देव्यै भृगुनन्दनायै नमोस्तु विष्णोरुरसिस्थितायै नमोस्तु लक्ष्मी कमलालयायै नमोस्तु दामोदर वल्लभायै नमोस्तु कांति कमलेक्षणायै नमोस्तु भूत्यै भुवनप्रसूत्यै नमोस्तु देवाधिभिरर्चितायै नमोस्तु नन्दात्मज वल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरिता हरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारी हृदयेश्वरीं भजे सरसि जनयने सरोजहस्ते धवलतरासुकगन्धमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् दिग्धस्थितिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथ गृहिणी ममृताब्धिपुत्री कमले कमलाक्ष वल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः बिल्वाटवीमध्यलसः सरोजे सहस्रपत्रे
सुख सन्निविष्टां अष्टां पदान् भोरुः पाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मी कमलासन पाणिना ललाटे लिखिता मक्षर पंक्तिमस्य जन्तोः परिमार्जय मातरंघ्रिणा ते धनिकद्वार निवास दुःखदोग्रीं अम्भोरुहं जन्मगृहं भवत्याः वक्षस्थलं भद्रगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम् स्तुवन्ति ये स्तुतिभिः रमाभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभाजिनो भवन्ति ते भुवि बुधभावितासयाः कनकधारास्तवं यश्चंकराचार्य निर्मितं त्रिसंजम्य पठे नित्यं सकुबेर समो भवेत्।